आगतनवान् भवति अग्निर्वामपामागतनो आगतनवान् भवति योरग्नेरागतनं वेध आगतनवान् भवति आपो वैरग्नेरागतनो आगतनवान् भवति कुडिकाल मुंदु पेट्टि माल वेय्यम य एवं वेध योपामागतनं वेध आगतनवान् भवति आगनेति परागनेति दुर्वारोहन्त पुष्पिणि अदाक्ष पुनरीकानि समुद्रस्यानाङ्गृहायिमे माला परिवर्तन मुहूर्त शुभ मुहूर्तस्तु एतस्य मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां अत्यंत आनुकूल्यता परसिद्धिरस्तु मिर्वयण्ड माला आगनेति परागनेति दुर्वारोहन्त पुष्पिणि अदाक्ष पुनरीकानि समुद्रस्य गृहायिमे हम क्या भी बंदे अब्बाई शतमानं भवति शतायुः पुरुषश्शतेन्द्रिय देवेन्द्रिये प्रतिष्ठति रोचनो रोचमानः शोभनः शोभमानः कल्याणः आगनेति परागनेति दुर्वारोहन्त पुष्पिणि अदाक्ष पुनरीकानि समुद्रस्यानां गृहायिमे माला परिवर्तन मुहूर्त शुभ मुहूर्तस्तु हतपानिग्रहणम्